नमो नमः आत्मीयः छात्राः। अद्य दिने वयं पश्यामः मम प्रिय नेता महात्मा गांधी। पहा बाळांनो, 10वीच्या बोर्डाच्या प्रश्नपत्रिकेमध्ये येणारा आणि अतिशय महत्त्वाचा प्रश्न वारंवार विचारला जातो, मम प्रिय नेता। आज मी तुमच्या समोर सादर करतेय महात्मा गांधी। पहा, गुर्जर प्रांते पोरबंदर नाम्नी ग्रामे एषः महात्मा जमीन अलभत। मोहनदास करमचंद गांधीः इति तस्य पूर्णनाम। अस्माकं प्रिय नेता राष्ट्रपिता महात्मा गांधीम् अस्ति। सः हि गतोपि जीवितम् एव अस्ति। यशस्विनो जनाः भौतिकेन शरीरेण म्रियन्ते, यशः शरीरेण तें सदा जीवन्ति। सत्यभाषणं सत्याचरणं तस्य जीवनदर्शनम् आसीत्। मनसि वचसि कर्मणि च तस्य एकता आसीत्। दक्षिण आफ्रिका देशे आङ्ग्ले एकदा एषः भारतीय इति तस्मै उपहासं कृत्वा तस्य साहित्यं बहिः क्षिप्तं। तदा एषः तत्र एव सत्याग्रहं कृत्वा भारतीयाणां पीडां हृतवान्। ततः भारतदेशम् आगम्य चम्पारण्ये कर्मचारिणां पक्षतः एव एतत् फलं सुफलं सत्याग्रहं कृतवान्। अग्रे अनेन सत्याग्रहं नाम्नां शस्त्रेण स बलाढ्यं ब्रिटिशं शासनं पराजयत। सामाजिकक्षेत्रे अपि तस्य कार्यम् उल्लेखनीयम् अस्ति। अहिंसा, खादी ग्रामोद्योगं प्रेरणं, हरिजनोद्धार, मद्यविरोधः एते सामाजिकाः कार्यक्रमाः तेन स्वयम् आचरिताम् उपादिष्टां च। तेन भारतीयाः स्वदेशवस्तूनां प्रयोगणां विदेशवस्तूनां परित्यागाय च प्रतिबोधिताः। सः स्वयं सत्याचरणम् अकरोत्। भारतीयाः भारतीयगौरवं च जनमानसे प्रतिबोधिताः अस्ति। तेन संस्कृतदानस्य महत्त्वं व्यापितं, हिन्दीभाषायाः प्रयोगश्च प्रसारितम् एव। सर्वधर्मसमभावः तस्य आन्दोलनस्य मूलम् आसीत्। स्वातन्त्र्ययुद्धे सः अनेकवारं कारागृहे निगृहीतम्। एतस्य अहिंसापूजकस्य मरणं हिंसया जातम् इति अहो दुर्दैवविलासः एव। तस्य त्यागेन नित्यां च भारतस्वातन्त्र्यम् अभवत्। अद्यापि वयं तस्य नीतिम् अनुसरन्तुम् एव यदि भारतं निर्मातुं प्रयतामहे तदेवं साफल्यं प्रयाता स्म। सत्यमेव जयते इति घोषवाक्यं बहु प्रसिद्धमेवम् अस्ति। अतः एषा नेता मम बहु प्रियः अस्ति। धन्यवादं। नमो नमः।